शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य चिरतवत्ताज्या परिषज्या परश्वतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमसन्मणम् वराजरात्मजं वन्दे शुकदातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने तदैकरूपरूपाय विष्णवे सर्वविष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच स्तुत्वा सम्मानशेषेण पावनादिजगन्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः तमर्चन्तः प्राप्नुयं मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं च वन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। श्रेयाश्रयं नित्यं समुचारुषमव्ययम् ध्यायं स्तुवन्नमस्यं श्रेयमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभगवद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः। यत्रत्या पुण्डरीकाक्षं स्तवैरर्चेन्नरस्तदा परमञ्यो महत्तेजः परमञ्यो महत्तपः परमञ्यो महद्ब्रह्म परमञ्यः परायणम्। पवित्राणां पवित्रञ्जो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोः नामसहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषीणां सहस्रस्य वेदो व्यासो महामुनि छन्दो नष्टुस्तदा देवो भगवान् देवकीसुतः। अमृतं बीजं शक्तिर्देवकीनन्दनः हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपनित्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् श्री अनुष्ठुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अवतांसूत्तमो पादविबीजम् देवकीनन्दनस्रष्टेति शक्ति उद्भवक्षोमणो देव इति परमो मन्त्रः शङ्करं नन्दकी चक्रीति कीलकम् शार्ङ्गसन्नागदाधरजित्यस्त्रम् तथाङ्गवाणि रक्षोद्वयिति नेत्रम् त्रिशामासामगस्सामेति कवचम् आनन्दं परब्रह्मेति ज्योति ऋतुः सुदर्शनः काल इति दिग्बन्धः विश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगाध्यानम्। श्रीलोकन्धप्रदेशे शुचिमणिविरसत्सैकतीं मौक्तिकानां मालाकृत्तासनस्वैकमणिनिकैं मौक्तिकैर्मण्डिताङ्गा
शुभैरप्रेरदप्रेरुपरिविरचितेन्मुक्तपीयूषवर्णीनानन्दीन पुनीयाधनिरणितगता शङ्खपाणिम् मुकुन्दा भूपादो यस्य लाभिर्विजलमुरण्यच्छन्दसूर्यौ जनेत्रे कन्नावाराशिरोद्यौर्मुखमभिधानो यश्च वास्तेजमब्धि अन्तस्थं यस्य विश्वं सुवर्णकरो भोजिगन्धर्वदैत्यै चित्रं तं रम्यतेदं त्रिभुवनवपुषं विष्णुमीशं नमामि साम्बाकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं गीतकौशेयवादं श्रीवत्साङ्गस्तुभोत्तादिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलौकिकनाथम् शयङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं ददतीरुपेक्षणम् वक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शरदा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आदीनमम्बुदश्यामभाजताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रे। ॐ विश्वस्मै नमः। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानद्भूतागम्यजगम्यजः सम्भवो भावनो भर्ता प्रभवः प्रभुरेश्वरः स्वयम्भो शम्भुरादित्यः पुष्कराक्षो महास्वरः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मनःप्रभुः विश्वकर्मा मनस्त्रष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रदर्शनः प्रभूतस्त्रिगुग्धाम पवित्रम् मङ्गलम् परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वधुर्वसुमनाः सत्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिवा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंश्रश्चतुर्भुजः भ्राजष्वद्भोजनम् भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वतुः पुरेन्द्रो वामनः प्रांशुरमोघः शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महावीर्यो महावीर्यो महाशक्तिर् महाद्युतिः अनिर्देश्य वपुः श्रीमानमेयात्मा महाद्विषक् महेश्वासो महीभक्ता श्रीनिवासस्वताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्बुधिः
मरीचिद्वमनोहंसुपर्णोऽभिजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमर्त्यः सर्वदिक्सिन्नः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुराजिः गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषानिमिषस्रग्नी वाचस्पतिरुजारधीः अग्रणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रवर्धनः आत्समर्तको वन्निलनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुग्दिभो सत्कर्ता सत्कृतः साधुर्जह्नम् नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुतिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः अर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभजो दुर्भरो वाग्मी महेन्द्रो वसुदो वसुः नैकरोगो बृहद्रोगः शिविविष्टः प्रकाशनः ओजस्तेजोद्युतिधः प्रकाशात्मा प्रतापनः रुद्धः सष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुश्चबिन्दुः औषधम् जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथौ अवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिगुद्युगावर्तो नैकमायो महाजनः अदृश्यो व्यक्तरूपश्च सहस्रजिननन्दजित् शिष्टो विशिष्टः शिष्टेष्टः शिखण्डीनो क्रोधः क्रोधकृत्कर्ता बिन्दुबाहुन्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतीक्षितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्नेश्वरः अनुकूलः शतावत्तः पत्नी पद्मनिपेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महाद्युद्धो कृष्णात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरोहितो मार्गो वेददामोदरः सः महीधरो महाभागो वेगवानमिताशरः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवस्थानः संस्थानस्थानदो ध्रुवः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रणुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरघोक्षजः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः स्थावरस्थाणुः प्रमाणम् बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महागणः अनिर्विण्णः सविक्षोभो धर्मयोगो महामगः नक्षत्रयेन नक्षत्रे क्षमः क्षामः समीहरः यज्ञो महेज्यश्च क्रतुः सत्रम् सदाङ्गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुखः सुखदः सुहृदि मनोहराजितक्रोधो वीरबाहुर्विदारणः स्वावनौषधो व्यापी नैकात्मानैककर्मकृते वत्सलो वत्से रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी धरदक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गहस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभद्गुरुः उत्तरो गोपजग्गोक्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपेन्द्रो भूरि दक्षिणः
सोमवामृतमः सोमः पुरुजित्पुरुषोत्तमः विनयोजयः सत्यसन्धो दाशानुः सात्वताम् प्रति जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निजनन्दात्मा महोदधिशयोऽन्तकः अजो महार्यः स्वाभाव्योजिता मित्रः प्रमोदनः आनन्दो नन्दनोऽनन्दस्यन्त्यसम्मातृविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः श्रीवदस्कृतचाध्यक्षो महासिंहः कृतान्तकृते आवराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्घर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधर्माखण्डपरशुब्दारुणो द्रविणप्रदः दिवसृक् सर्वजिज्ञासो वाचस्पतिरजो निजः कृतानापावगः सामनिर्वाणम् भेषजम् भिषग् सन्न्यासगच्छमशान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिरस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवृत्ते निवृत्तात्मा संक्षेत्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम् नरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविधावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः सर्वः सङ्गस्वतानन्दो नन्द्यज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्तेत्तिच्छिन्न संशयः उदेर्नः सर्वतश्चक्षुरनीशश्शाश्वतस्थिरः भोजयो भूषणो भोजर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिश्चूरगणेश्वरः लोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामबालः कामी कान्तः कृतागमः अनिर्देश्यवपुर्विष्णुर्वेदोऽनन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मगद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्राह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तः प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिरमामयः मनोजवत्येत् सकलो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शोधमेनो यदुश्रेष्ठः सन्निवासस्यामुनः भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दृध्वलोधापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शतागुणः एकोनैकस्तवः कट्किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दराङ्गदी वीरः विषमश्योर्णो हृषाशीरजलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृज सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो विग्रहो यग्रो मेघलिङ्गो महाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्बाहुश्चतुर्वेदविदेकवान् समावर्तो निवृत्तात्मा संजयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नावत्सुलोचनः अर्को वाजनः शृङ्गे जयन्द्रः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाप्रदो महागत्तो महाभूतो महानिधे कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः
अमृतासोमृतवपः सर्वज्ञम् सर्वतो मुखः सुलभः सुमृतः न्यग्रोदौम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः सहस्राख्यः सप्तजिह्वः सप्तैकाः सप्तवाहनः अमोत्तिरणभो चिन्त्यो भयगद्भयनाशनः अनन्तरस्थूलो निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभत्कथितो योगी योगीशः सर्वकामदः आश्रवश्रवणः क्षामः सुवर्णो वायुवाहनः धनध्वरो धनुर्वेदो दण्डो दमयितागमः अपराजितः सर्वतो नियन्ता नियमो यमः तत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियारुहार्यः प्रियगत्प्रीतिवर्धनः प्रियाय जगद्योजः सुरजर्हुतभग्निभुः रविर्विलोचनः सूर्यः सवितारविलोचनः अनङ्गामतमद्भोक्ता सुखदमनैकदाग्रजः अनिर्विण्णः सदा मर्षे लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्तितः स्वस्तिगः स्वस्तिभः स्वस्तिदक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्योर्जितशासनः सप्तादिगः शब्दतः शशिरः सर्वनीकरः अक्रोरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वेदभयः पुण्यः श्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्रनाशनः वीरः रक्षणः सन्दो जीवनम् पर्यवस्थितः अनन्तरश्रेयर्जितमन्यभयावहः चतुरश्लोकभेदात्मा विदशो व्यादिशो दिशः अनादिर्भोर्भवो लक्ष्मी श्वेरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारविलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगतत्वथाचारः प्राणदः प्रणवः प्रणः प्रमाणम् प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भुवस्वत्वरुत्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तगद्यज्ञगुह्यमन्नमन्नादयेव च आज्ञयोनिः स्वयम् जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पावनाशनः शङ्खभृन्दकी चक्रीशाङ्गभन्दागदाधरः रथाङ्गपाणिरक्षाभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधोन्नमयिनी वनमालीगदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालीगदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालीगदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इति कीर्तनीयस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानामशेषेण प्रकीर्तितम् एदम् शृणुयाम् नित्यम् यश्चाभिपरिकीर्तयेत् नाशुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्ततो ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्योधनतमद्धस्याच्छूद्रः सुखमवाप्नुयात् धर्माप्ति प्राप्नुयात् धर्ममर्थाप्ति चाप्तमाप्नुयात् कामनवाप्नुयात् कामी प्रजाप्ति चाप्नुयात् प्रजाः भक्तिमान्यः सदोत्थाय तद्गतमानसः सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् न प्राप्नोति विपुलम् ज्ञातिप्राधान्यमेव च अचलाम् श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयम् क्वचिदाप्नोति वीर्यम् तेजश्च विन्दति भवत्यरोगोद्युतिमान् भवरूपगुणान्वितः रोगात्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु उच्येतावन्न आपदः दुर्गान्यतिरत्याशूरुणः पुरुषोत्तमम् स्वनामसहस्रेण नित्यम् भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापवियुक्तात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानामशुभम् विद्यते क्वचित्
जन्म मृत्युजरा व्याधि भयम् नैवोपजायते इमम् स्तवमधीजानः श्रद्धा भक्ति समन्वितः विद्येतात्मा सुभक्षान्ति श्रीधति स्मृतिकीर्तिभिः न क्रोधो न जनात्सर्यम् न लोभो न शुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे योऽस्य चन्द्रार्कनक्षत्रम् खन्दिशो भुवन्महोदधिः वासुदेवस्य वीर्येण विदधानि महात्मनः ससुरासुरगन्धर्वम् स्वयक्षोरगराक्षसम् जगद्वशे भक्तदेदम् कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्ध्यस्तम् तेजोबलम् धृतिः वासुदेवाच्युतनान्याहुः क्षेत्रम् क्षेत्रज्ञरेव च सर्वागमानामाचारः प्रथमम् परिकल्पितः आचारः प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयमपि ततो देवा महाभूतानि धातवः जङ्गमाजङ्गमम् चेदम् जगन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्याश्चित्तादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वम् जनार्दनात् एको विष्णुम् महद्भूतम् पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्यभूतात्मा भुङ्क्ते विश्वभुगव्ययः इमम् स्तवम् भगवतो विष्णोर्व्यासेन कीर्तितम् अथेद्यजिच्छेत् पुरुषः श्रेयः प्राप्तुम् सुखानि च विश्वेश्वरवचम् देवम् जगतः प्रभोव्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न ते यान्ति पराभवोन्नमयिति अर्जुन उवाच पद्मभक्तविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् प्राता भवजनार्दन श्रीभगवानुवाच यो माम् नाम सहस्रेण स्तोतिक्षति पाण्डव सोऽहमेकेन श्लोकेन स्तुतयेव न संशयः स्तुतयेव न संशयोन्नमयिति यादौवाच वासनात्वासुदेवस्य वासितम् ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते वासुदेव नमोऽस्तुतोन्नमयिति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहम् प्रभो ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने राम नाम वराननोन्नमयिति ब्रह्मोवाच नमोऽस्तुनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणोन्नमयिति सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिभृगानीतिम् मतिम् मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम् परित्राणाय साधूनाम् विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे पार्थाभिषण्णाः शिथिलाश्च भीताः वर्तमानाः सङ्केत्य नारायण शब्दमात्रम् विमुक्तदुःखात् सुखिनो भवन्तु।